वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे पृष्ठसङ्ख्या संस्कृतभाषायाः अपि न ज्ञातात् निस्सरति। संस्कृतभाषायाः उगमः कदा अभवत् वयं के न जानीमः इति। अत्र उगमः इति शब्दस्य प्रयोगः कृतः अस्ति। तर्हि किं वक्तव्यं तस्मिन् अर्थे इति चेत् उद्गमः इति उत्पत्तिः इति वा प्रयोक्तव्यम्। उगमः इति न वक्तव्यम्, उद्गमः इति वा उत्पत्तिः इति वा प्रयोगः करणीयः। किमर्थम् इति चेत् उद्गमः इत्यत्र उत् उपसर्गपूर्वकस्य गम धातोः भावे अप प्रत्ययः उद्गमः इत्यत्र। उत्पत्तिः इत्यत्र अपि उपसर्गः उत् एव। उत् इति उपसर्गः पतलृ धातोः क्तिन् प्रत्ययः तत्र उत्पत्तिः इत्यत्र। उभयत्रापि अर्थ वयं 22 उपसर्गान् उतः नास्ति। उ इति उपसर्गः न कोऽपि अस्ति, किन्तु उ इति उपसर्गः नास्ति। अतः उपसर्गस्तव्यः, तदा उद्गमः इति रूपं भवति। अथवा उत्पूर्वकः पतलृगतौ धातुः वा प्रयोक्तव्यः। उत्पत्तिः कदा अभूत् इति अनन्तरवाक्यमस्ति। किमर्थम् आगतम् इति पृष्टे सति तेन उक्तं तूष्णीम् आगतम्। कश्चन अस्माकं गृहं वा कार्यालयं वा आगच्छति। तमुद्दिश्य प्रश्नं कुर्मः, किमर्थम् आगतम् इति। तस्य आगमनस्य विशिष्टं किमपि कारणं न भवति, एवमेव आगतवान् भवति सः। सः वाक्यम् उच्चारयति, तूष्णीम् आगतम्, तूष्णीम् आगतम् इति वाक्यं प्रयुङ्क्ते। एवं प्रयोगः न करणीयः। निष्कारणम् आगतम्, विशेषकारणं विना एव आगतम् इत्यादीनि वाक्यानि प्रयोक्तव्यानि। किमर्थम् आगतम्? विशेषकारणं नास्ति चेत् तथैव कथ्यताम्, विशेषकारणं विना एव आगतम्। किमपि कारणमेव नास्ति चेत् निष्कारणम् आगतम् इत्येव उच्यताम्। तूष्णीम् आगतम् इति न वक्तव्यम्। किमर्थम् इति चेत् अत्र तूष्णीम् इति पदम् अस्थाने। तूष्णीम् इति पदं तु संस्कृते अस्ति एव, किन्तु अत्र प्रयोगः अस्थाने। तूष्णीम् इति मौनार्थकम् अव्ययम्, मौनम् इति अर्थं बोधयति। तथा हि अमरः मौने तु तूष्णीं तूष्णीकाम् इति। प्रायः वयं तूष्णीकाम् इत्यस्य प्रयोगं न कुर्मः, किन्तु तदपि एकम् अव्ययमस्ति। तूष्णीम् इति प्रयोगं तु कुर्मः एव। मौनं नाम किम्? मौनं नाम निर्वचनस्थितिः। वचनमेव तत्र न भवति, निर्वचनस्थितिः। प्रकृतवाक्ये निर्वचनस्थितेः सवचनस्थितेः वा जिज्ञासा नास्ति। किमर्थम् आगतम् इति प्रश्नं करोति, तस्य जिज्ञासा निर्वचनस्थितिः तो सवचनस्थितिः इति वा नास्ति एव। किन्तु अत्र किमस्ति इति चेत्
कारणजिज्ञासा अस्ति। अतः उत्तररूपेण निष्कारणादयः शब्दाः प्रयोक्तव्याः। निष्कारणम् आगतम्, विशेषकारणेन विना आगतम् इति वा प्रयोगः करणीयः। प्रादेशिकभाषायां केषाञ्चित् पदानाम् अर्थद्वयं भवति। प्रसंगानुगुणं सः अर्थः अवगम्यते। अर्थसूक्ष्मताम् अजानानाः केचन सर्वत्रापि एकमेव पदं प्रयुञ्जते अनुवादाद्यवसरे, तदा एतादृशाः दोषाः सम्भवन्ति। अस्माभिः तस्य निवारणं करणीयमस्ति। तर्हि किमर्थम् आगतम् इति प्रश्नः यदि क्रियते, विशेषकारणं नास्ति चेत् विशेषकारणेन विना एव आगतम् अथवा निष्कारणम् आगतम् इत्येव वक्तव्यम्। अग्रिमं वाक्यमस्ति, सभायाम् अतिथिं परिचाययता कार्यकर्त्रा उक्तम्। किमुच्यते? भवन्तः महान्तः कवयः इति। कल्पनां कुर्वन्तु, काचित् सभा प्रवर्तमाना अस्ति। सभायाम् अतिथिरूपेण कश्चन कविः आगतवान् अस्ति। कार्यक्रमसञ्चालकः तस्य परिचयं कारयन् अस्ति। सः वदन् अस्ति, भवन्तः महाकवयः। भवन्तः इति वदन् अस्ति, पार्श्वे उपविष्टं दर्शयित्वा सः वदन् अस्ति, भवन्तः महान्तः कवयः। एषः महाकविः इति वाक्यविन्यासः वरं स्यात्। यदि बहुवचनप्रयोगः करणीयः एव इति महती इच्छा अस्ति तर्हि एते महान्तः कवयः इति प्रयोगः क्रियताम्। परिचयकथनसमये अंगुलिनिर्देशपूर्वकं हिंदी भाषया उच्यते आप इति। मंचे यः उपविष्टवान् अस्ति तस्य विषये परिचयः कार्यते। आप बड़े विद्वान है। यः वक्ता अस्ति तस्य मुखं तु सभाम् उद्दिश्य अस्ति। हस्तः एतं जनं दर्शयति। सः वदन् अस्ति, आप बड़े विद्वान है। तस्य संस्कृत अनुवादः साक्षात् भवन्तः महान्तः कवयः सन्ति इति भवति। संस्कृतशैली ततः भिन्ना। तु भवच्छब्दः कश्चन सन्निकर्षे अस्ति, समीपे अस्ति चेत् तत्र एषः इति, अयम् इति, असौ इति वा प्रयोगः करणीयः। आवश्यकं चेत् बहुवचनरूपस्य प्रयोगः क्रियतां नाम, किन्तु भवच्छब्दस्य प्रयोगः तस्मिन् अर्थे न क्रियते। अतः एषः इति प्रयोगः एव युक्तः। आदरार्थे सर्वत्र बहुवचनान्तप्रयोगः अपि न युक्तः। प्रादेशिकभाषायां तु आदरद्योतनाय बहुवचनान्तता एव प्रयुज्यते। संस्कृतभाषायां तु वर्यमान्यादयः आदरसूचकाः शब्दाः। एकवचनान्तं तान् आदरार्हान् अपि निर्गति एव। एकवचनान्तं रूपं प्रयुक्तं चेदपि कवेः विषये उच्यते एषः कविवर्यः, एषः महान् कविवर्यः। वर्यादयः शब्दाः प्रयुक्ताः चेत् वरम्। अतः आदरद्योतनाय वर्यमहोदयादीनां प्रयोगपुरस्सरम् एकवचनान्तप्रयोगः न दोषाय सर्वथा। अतः अत्र अंशद्वयमस्ति। एकं तु व्यक्तेः विषये बहुवचनस्य प्रयोगः नावश्यकः इति एकः विषयः। द्वितीयः विषयः
सन्निकर्षे स्थितस्य जनस्य विषये यदा सभामुद्दिश्य उच्यते तदा भवान् महाकविः, भवन्तः महाकवयः, एवं प्रयोगः न करणीयः। तर्हि भवान् इति प्रयोगः कदा करणीयः? कञ्चित् जनम् उद्दिश्य यदा भवच्छब्दस्य प्रयोगः क्रियते, किम् अस्माकं दृष्टिः तमेव पश्यन्ती अस्ति, तदा उच्यताम्। मम नाम विश्वासः, भवतः नाम किं, भवान् कः इति यदा अहं पृच्छन् अस्मि, मम दृष्टिः तमेव जनं पश्यति चेत् तदा तस्मिन् प्रयोगे दोषः नास्ति। किन्तु दृष्टिस्तु अन्यत्र अस्ति, अभिनयेन पार्श्वे विद्यमानं दर्शयन् अस्ति, भवान् महाकविः इति न वक्तव्यम् इति तात्पर्यम्। अतः जागरूकाः भवेम। भवान् महाकविः इति तस्मिन् अर्थे न प्रयोक्तव्यं। तस्मिन् अर्थे तु एषः महाकविः। यदि तमुद्दिश्य एव कथ्यते, कविमहाराजः अथवा कविराजः आगतवान् अस्ति, तेन सह सम्भाषणं क्रियमाणमस्ति, तदा तमुद्दिश्य वदन् अस्मि, भोः भवान् महान् कविः अस्ति, भवान् एव सभामुद्दिश्य वदतु, तद्वाक्यं युज्यते। तज्जागरूकाः भवेम। अग्रिमं वाक्यमस्ति, तत्र भवन्तो भवन्तः सर्वे प्रणम्यन्ते अस्माभिः। भवन्तः प्रणम्यन्ते, विशेषणं तत्र उच्यते, तत्र भवन्तो भवन्तः सर्वे प्रणम्यन्ते अस्माभिः। ग्रन्थकारः लिखति, तत्र भवन्तः सर्वे इति प्रयोगः प्रशस्ततरः। पूर्वस्मात् वाक्यात् इदं वाक्यं कथं भिन्नम् इति चेत्, तत्र भवन्तः भवन्तः, द्वितीयवारं भवन्तः इति शब्दः अस्ति, सः शब्दः अस्मिन् वाक्ये त्यक्तः अस्ति। तत्र भवन्तः सर्वे इति प्रयोगः प्रशस्ततरः। तत्र भवन्तः, अत्र भवान् इत्यादयः पदसमुदायाः पूज्यवचनाः। सः जनः पूज्यः अस्ति इति बोधयितुम् अहं तत्र भवान्, अत्र भवान् इति प्रयोगं कर्तुं शक्नोमि। तत्र पदसन्निधाने पूज्यार्थाभिधानेपि भवच्छब्दः सर्वनामत्वं तु न जहाति। भवच्छब्दः सर्वनामान्तर्गतः अस्ति। सर्वादीनि सर्वनामानि, तेषु शब्देषु भवच्छब्दः अपि कश्चन अस्ति। तत्र भवान् इति वदति चेत् तत्र भवच्छब्दः अस्ति। तत्र भवान् शब्दस्य पूज्यः इति अर्थः। तत्र भवान् शब्दस्य यदा पूज्यः इति अर्थः उक्तः अभवत्, तदा तस्य शब्दस्य सर्वनामत्वं यदस्ति तद् गतं न भवति। भवच्छब्दः सर्वनामत्वं तु न जहाति, न परित्यजति। अतः एव नाटकादिषु तत्र भवच्छब्दस्य अनन्तरं नाम्नः एव प्रयोगः दृश्यते। तत्र भवान् दुष्यन्तः उदाहरणमस्ति। यथा तत्र भवान् कालिदासः आह। तत्र भवान् अनन्तरं पुनः भवान् इति नास्ति। तत्र भवान् कालिदासः आह, तत्र भवान् दुष्यन्तः वदति। एवं किन्तु तत्र भवन्तो भवन्तः इत्येषा आनुपूर्वी तु प्राचुर्येण दृश्यते लोके। विशेषतया संस्कृतज्ञानां मण्डले एषः प्रयोगः बहुधा श्रूयते। तत्र भवन्तो भवन्तः आगताः सन्ति इत्यादि प्रयोगाः श्रूयन्ते। तस्मात् करिकलभादिषु यथा तथैव अत्रापि
तत्र भवच्छब्दस्य पूज्यार्थमात्राभिधायकत्वम् इति अभिप्रयन्ते वैयाकरणाः। एते व्याकरणशास्त्रज्ञाः ये सन्ति वैयाकरणाः, एते वैयाकरणाः कठिनहृदयाः न सन्ति। वैयाकरणाः सन्ति परमकारुणिकाः। ते जानन्ति अस्मादृशाः एतादृशं प्रयोगं कुर्मः इति। तर्हि तस्य काचित् गतिः चिन्तनीया इति चिन्तयित्वा ते एवं वदन्ति, यदि कदाचित् तत्र भवन्तः भवन्तः इति प्रयोगः क्रियते चेत् कथं समर्थनं करणीयम्? भवच्छब्दस्य तो सर्वनामत्वम् अस्ति। तत्र भवान् इति वदति चेत् तत्र भवान् शब्दस्य पूज्यः इत्यर्थः। अनन्तरं तस्मिन् समये सर्वनामत्वम् उक्तमेव अस्ति खलु, पुनः किमर्थं सर्वनाम्नः भवच्छब्दस्य प्रयोगः इति प्रश्नः भवितुम् अर्हति। एषः आक्षेपः। समाधानं तु एवमस्ति, करिकलभादिषु यथा तथैव। करिकलभः इति कश्चन शब्दः संस्कृते प्रसिद्धः अस्ति। कलभशब्दस्य कः अर्थः? गजस्य शिशुः कलभशब्देन उच्यते। कलभः आगतः इति उच्यते चेत् गजस्य शिशुः, गजस्य पुत्रः, वत्सः, सः आगतवान् इत्येव अर्थः। न तु सिंहशिशुः अथवा व्याघ्रशिशुः आगतः इति न। कलभः आगतः इत्युक्ते गजशिशुः आगतः इत्येव अर्थः। तर्हि अपि कुत्रचित् करिकलभः इति शब्दस्य प्रयोगः क्रियते। करिकलभः, करिशब्दस्य गजः इत्येव अर्थः। तर्हि गज पुनः गजपुत्र, गजपुत्रः करिकलभः इत्यस्य तथा अर्थः भवति। तदा कथं साधनम् इति चेत् प्रथमवारं मुक्तस्य करिशब्दस्य गजः इत्यर्थः, कलभशब्दस्य यद्यपि गजशिशुः गजपुत्रः इति अर्थः अस्ति, तमर्थं परित्यज्य केवलम् अर्भकः शिशुः तावानेव अर्थः गृह्यते। अतः करिकलभः इति प्रयोगः युज्यते इति तेषां कथनम्। अहम् अन्यदपि उदाहरणं दर्शयितुम् इच्छामि। कुरुपाण्डवन्यायः इति कश्चन न्यायः अस्ति संस्कृते। कौरवाः पाण्डवाश्च सन्ति। कौरवाः इत्यस्य कः अर्थः? कुरुवंशे जाताः इत्यर्थः। पाण्डवाः कस्मिन् वंशे जाताः? पाण्डवाः अपि कुरुवंशे एव जाताः। अतः वस्तुतः पाण्डवाः अपि कौरवाः एव। दुर्योधनादयः यथा कौरवाः सन्ति, तद्वदेव युधिष्ठिरादयः अपि पाण्डवाः एव। केषुचित् प्रसङ्गेषु सर्वेपि कौरवाः आगच्छन्तु इति उच्यते चेत् तदा एते सर्वे 500 जनाः अपि आगन्तुम् अर्हन्ति, केवलं कौरवशब्दः प्रयुज्यते चेत्। कौरवाः पाण्डवाश्चापि आगच्छन्तु इति यदि उच्यते तदा तु कौरवशब्दस्य अर्थः केवलं धृतराष्ट्रस्य पुत्राः। पाण्डवशब्दस्य अर्थः पाण्डोः पुत्राः युधिष्ठिरादयः। अतः प्रसङ्गवशात् कौरवपाण्डवानां मध्ये युद्धं प्रवृत्तम् इति वाक्यमस्ति। तत्र कौरवशब्दस्य अर्थः धृतराष्ट्रस्य पुत्राः, पाण्डवाः नाम पाण्डोः पुत्राः, तेषां मध्ये परस्परं युद्धं प्रवृत्तम्। तादृशेषु प्रसङ्गेषु कौरवशब्दस्य दुर्योधनादयः इत्येव केवलम् अर्थः यथा गृह्यते,
तथैव करिकलभः इत्यादिषु वाक्येषु कलभशब्दस्य शिशुः अर्भकः वत्सः तावानेव अर्थः गृह्यते। तद्वदेव तत्र भवान् भवान् इति वाक्यस्य प्रयोगः क्रियते चेत् तत्र तत्र भवान् इति शब्दस्य पूज्यः इति तावानेव अर्थः गृहीतव्यः। यद्यपि सर्वनाम्नः अर्थः अपि तस्य अस्ति, किन्तु तत्र भवान् इत्यस्य पूज्यः इति तावानेव अर्थः गृहीतव्यः। एवं साधयन्ते परमकारुणिकाः वैयाकरणाः। अतः एषः लिखति पूज्यार्थकमात्राभिधायकत्वम् इति अभिप्रयन्ते वैयाकरणाः। अतः तत्र भवन्तो भवन्तः इति प्रयोगः अशुद्धः इति वक्तुं न शक्यते। अप्रशस्ततातो आरोप्येत कैश्चित्। अन्ये केचन तथा प्रयोगः न तथा प्रशस्तः, प्रशस्ततरः प्रयोगः नाम तस्य परिहारः एव इति केचन वदेयुः। प्रयोगं कुर्वन्ति एव चेत् साधयितुं मार्गः अस्ति। अतः तत्र भवन्तो भवन्तः इति संस्कृतविदुषां लोके प्रसिद्धं वचनं यदस्ति तत् दोषाय न इति अस्माभिः अवगन्तव्यम्। अग्रिमं वाक्यमस्ति वराकेन तेन महत्कष्टम् अनुभूतम्। कश्चन अस्ति, सः वराकः अस्ति। वराकः इत्यर्थे अन्योपि कश्चन शब्दः अस्ति तपस्वी इति। इत्युक्ते महान् पराक्रमी धीरः तादृशः नास्ति, सर्वं मौनेन सहते तादृशः कश्चन अस्ति। तस्मिन् अर्थे वराकः इति शब्दस्य प्रयोगः अस्ति। वराकेन तेन महत्कष्टम् अनुभूतम् इति वाक्यमस्ति। अत्र वराकेन वराकेन तवर्गस्य पंचमः वर्णः नकारः वराकेन इत्यत्र इति अशुद्धम्। तर्हि किं वक्तव्यम् इति चेत् वराकेण वराकेण टवर्गस्य अन्तिमः वर्णः नकारः वराकेण इति वक्तव्यम्। किमर्थम्? अत्र नकारस्य णत्वम् आगतम् अस्ति। कथं णत्वम् आगच्छति इति चेत् णत्वस्य निमित्तं रेफः षकारः ऋकारः वा। रेफः य र ल व यत्र रकारः अस्ति रेफः, तथैव षकारः मूर्धन्यः षकारः षण्मुखः इत्यत्र यः षकारः अस्ति सः षकारः, तथैव ऋकारः ऋषिः इति वदामः सः ऋकारः। एते त्रयः रेफ षकारयोः परः ऋकारात् परश्च नकारः णत्वं प्राप्नोति। तर्हि णत्वं कः प्राप्नोति इति चेत् नकारः णत्वं प्राप्नोति। कुत्र विद्यमानः नकारः इति चेत् रेफस्य अनन्तरं वर्तमानः, षकारस्य अनन्तरं वर्तमानः, ऋकारस्य अनन्तरं वर्तमानः नकारः णत्वं प्राप्नोति। सूत्रं किमिति चेत् रसाभ्यां नो णः समानपदे। सूत्रमेतत् रसाभ्यां नः णः नकारस्य णत्वं भवति समानपदे इति सूत्रं। तथैव ऋवर्णान्तस्य णत्वं वाच्यम् इति वार्तिकमपि अस्ति। इति वार्तिकञ्च अत्र प्रमाणम्। अतः सूत्रेण वार्तिकेन च एषः अर्थः सिद्धः। नकारस्य नकारः भवति कः इति चेत् रेफस्य अनन्तरं षकारस्य अनन्तरं
ऋकारस्य अनन्तरं नकारः अस्ति चेत् तस्य णत्वं भवति इति अर्थः सिद्धः अभवत्। निमित्त नकारयोः मध्ये रेफ शकार ऋकार एते निमित्तभूताः। निमित्तस्य नकारस्य च मध्ये अट्कुप्वादयः सन्ति चेदपि णत्वं प्रवर्तते। अन्ये केचन वर्णाः भवितुम् अर्हन्ति। के ते वर्णाः इति चेत् अट् कुप् आङ् नुम् व्यवायेपि इति किञ्चन सूत्रम् अस्ति। अट् कुप् आङ् नुम् व्यवायेपि इति सूत्रेण वराकेण इत्यत्र निमित्तस्य रेफस्य अनन्तरम् आकार ककार एकाराः सन्ति। वराकेन इति आरम्भे भवति। वराकेन पृथक् पृथक् विभज्य लिखन्तु। वा उ अस्ति, आ अस्ति। रा इत्यत्र ऋ अस्ति, आकारः अस्ति। केन इत्यत्र ककारः अस्ति, एकारः अस्ति, अनन्तरं नकारः अस्ति। रा अत्र रकारः अस्ति, अत्र तु नकारः अस्ति, मध्ये केचन वर्णाः सन्ति। वराकेण के वर्णाः सन्ति इति चेत् एकः आकारः अस्ति, एकः ककारः अस्ति, एकः एकारः अस्ति। एते त्रयः वर्णाः सन्ति। एते वर्णाः सन्ति चेदपि णत्वं भवति एव। किमर्थम्? अट् कुप् आङ् नुम् व्यवायेपि इति सूत्रमस्ति। अट् वर्णाः, अट् इति प्रत्याहारः, तदन्तर्गताः सर्वेपि वर्णाः भवन्ति चेदपि कुप् पुनः कवर्गः इत्यादि इत्यादि अस्ति। अतः एते वर्णाः सन्ति चेदपि णत्वं प्रवर्तते। अतः अत्र विद्यमानाः वर्णाः के इति चेत् आकारः, ककारः, एकारश्च। तस्मात् कारणात् णत्वं भवति एव। एतद् णत्वं नित्यं नियमेन भवति। नकारः भवति भवत्येव। अतः वराकेण इत्येव प्रयोक्तव्यम्। वराकेण णत्वस्य प्रयोगः अस्माभिः करणीयः एव। एतादृशानि अन्यानि कानिचित् उदाहरणानि यथा शुष्कानि इति न वक्तव्यं, शुष्काणि नकारः वक्तव्यः। एकम् उदाहरणं केवलं पश्यामः। शुष्काणि इत्यत्र वर्णविभागं कुर्मः। श उ अनन्तरं श्का, षकारः, मूर्धन्यषकारः श अस्ति, अनन्तरं ककारः अस्ति, आकारः अस्ति, नकारः अस्ति। अत्र ये मध्ये वर्णाः सन्ति, निमित्तस्य षकारस्य अनन्तरं नकारस्य च मध्ये ये वर्णाः सन्ति ते अट् कुप् आङ् नुम् व्यवायेपि इति सूत्रेण उक्तेषु वर्णेषु अन्तर्गताः भवन्ति। तस्मात् कारणात् णत्वं भवति एव। शुष्काणि इति वक्तव्यम्। एवमेव वैशेषिकानां दोषः शुद्धं तु रूपमस्ति वैशेषिकाणां नकारः। वृषभानां दोषः शुद्धं रूपमस्ति वृषभाणां नकारः। निरूपकेन दोषः निरूपकेण णत्वसहितं रूपं प्रयोक्तव्यम्। द्रवद्रव्येन द्रवद्रव्येन दोषः द्रवद्रव्येण णत्वसहितं रूपं वक्तव्यम्। विश्वासार्हानां नकारः उक्तः चेत् दोषः विश्वासार्हाणां नकारस्य प्रयोगः करणीयः। पितृव्यानां दोषः पितृव्याणां नकारस्य प्रयोगः करणीयः।
क्षत्रियाणां नकारः अस्ति दोषः क्षत्रियाणां तक्षकेन नकारः अस्ति दोषः तक्षकेण नकारः आवश्यकः शुद्धं रूपम् त्रिवर्षीयेन दोषः त्रिवर्षीयेण नकारः वक्तव्यः संभाषणशिबिरादिषु वयं यदा एकवचनरूपम् उक्त्वा बहुवचनस्य अभ्यासं कारयामः तदा कुत्रचित् नकारः भवति कुत्रचित् नकारः न भवति अस्माकं सम्यक् ज्ञानम् आवश्यकम् पुष्पाणि पुष्पं पुष्पाणि पत्रं पत्राणि वस्त्रं वस्त्राणि चित्रं चित्राणि नगरं नगराणि एवं रूपाणि भवन्ति पुनः अन्यत् पुस्तकं पुस्तकानि अतः कुत्रचित् नकारस्य नकारः न भवति कुत्रचित् भवति यत्र भवति तद् नित्यं भवति एतादृशस्थानेषु अतः किञ्चित् जागरूकतया अस्माभिः अवधानं कर्तव्यम् अग्रे अस्ति नत्वसम्बद्धं विषयमेव किञ्चित् अनुवर्तयते ग्रन्थकारः विषयेऽस्मिन् विमर्शकाणाम् आशयः अन्यः एव अस्ति विमर्शकाणां नकारः लेखनीयः इति भवद्भिः उक्तमस्ति तदर्थम् अहं लिखामि विमर्शकाणाम् इति कश्चन लिखितवान् ग्रन्थकारः वदति विमर्शकानाम् इति वक्तव्यम् नत्वम् अत्र न संभवति किमर्थम् इति चेत् अत्र नत्वस्य निमित्तं रेफः विमर्शकानाम् इत्यत्र विमर् तत्र एकः रेफः अस्ति निमित्तं तु रेफः अस्ति रेफनकारयोः मध्ये षकारः अपि अस्ति सः नत्वस्य बाधकः अट् कुपु आङ् नुम् एतेषु षकारः अन्तर्गतः न भवति यदि षकारः तेषु अन्तर्गतः भवति तर्हि नत्वस्य निषेधः नास्ति इति नत्वं करणीयमासीत् षकारः तदन्तर्गतः नास्ति रेफ षकारयोः रेफ नकारयोः मध्ये षकारः अपि अस्ति स च नत्वस्य बाधकः भवति अतः अत्र नत्वं न भवति एतादृशानि सन्ति बहूनि उदाहरणानि अतः निमित्तनकारयोः मध्ये विघ्नकारकाः वर्णाः सन्ति किम् इति परिशील्य एव नत्वं कर्तव्यम् के विघ्नं न कुर्वन्ति इति चेत् अट् अ इ उ नु अ इ उ ऋ लृ ए ओ ऐ औ ह य व र ट अट् इत्यनेन अकारः तत्र टकारः एतदन्तर्गताः मध्ये विद्यमानाः वर्णाः पुनः कवर्गः एते केचन वर्णाः अट् कुपु आङ् नुम् इत्यादयः एते सन्ति चेत् नत्वस्य बाधकत्वं नास्ति णत्वं भवति एतद् अतिरिच्य अन्यः कोऽपि वर्णः अस्ति चेत् णत्वस्य बाधकत्वम् आगतम् अतः निमित्तनकारयोः मध्ये विघ्नकारकाः वर्णाः सन्ति किम् इति परिशील्य एव नत्वं कर्तव्यम् एतादृशानि अन्यानि कानिचित् उदाहरणानि यथा कार्यदर्शिणा इदानीम् आरम्भे नकारसहितं रूपम् उच्यते एतद् अशुद्धं कार्यदर्शिणा इति अशुद्धं शुद्धं तु
कार्यदर्शिना, राजकीयेण नकार सहितं रूपम् अशुद्धं, राजकीयेन नकार सहितं रूपं शुद्धं, प्रतिमाणां नकार सहितं रूपम् अशुद्धं, प्रतिमानां नकार सहितं रूपं शुद्धं, नर्तकाणाम् अशुद्धं, नर्तकानां शुद्धम्, अर्चकेण अशुद्धमस्ति, अर्चकेन शुद्धं, चर्च्यमाणः, चर्च्यमाणः विषयः, चर्च्यमाणः इति अशुद्धं, चर्च्यमानः इति शुद्धं, दृश्यमाणम् अशुद्धं, दृश्यमानम् इति शुद्धम् अस्ति। एतावदेव स्मरणीयम्। निमित्तं नकारः, एतयोर्मध्ये वर्णाः के सन्ति? अट् कुप् आङ् नुम् व्यवायेपि तस्मिन् सूत्रे उक्ताः वर्णाः सन्ति चेत् नत्वं क्रियताम्, नास्ति चेत् नत्वं न करणीयम् इति स्मर्तव्यम्। तत्सम्बद्धमेव, नत्वसम्बद्धमेव इतोपि किञ्चिदस्ति। केनचित् महानुभावेन सीतायणम् इति ग्रन्थः लिखितः। रामायणम् इति ग्रन्थः सुप्रसिद्धः अस्ति, तस्य रामस्य एव प्राधान्यमस्ति। कस्यचित् मनसि अभासत किमर्थं रामस्य प्राधान्यं तावत् दातव्यं, सीतायाः एव प्राधान्यं कल्पयित्वा मया नूतनं किञ्चित् लिख्यते इति कश्चन ग्रन्थः लिखितः। तस्य ग्रन्थस्य नामकरणं कृतं सीतायणं। रामायणम् अस्ति, एतद् सीतायणम् इति केनचित् ग्रन्थः लिखितः अपि। सीतायणम् इति ग्रन्थः लिखितः। यदि तादृशः ग्रन्थः लिखितः भवति, नामकरणं कर्तव्यं, तर्हि सीतायनम् इति प्रयोक्तव्यं। सीतायनम् इति प्रयोक्तव्यं। सीतायणम् इति अपशब्दः। किमर्थम् इति चेत् नत्वप्राप्तेः निमित्तं भवति रेफः षकारः वा। पूर्वमुक्तमस्ति रेफः स्यात्, षकारः स्यात् अथवा ऋकारः स्यात् इति उक्तमस्ति। अटुपूप आङ्वादीनां व्यवधाने सत्यपि नत्वं भवति निमित्ते सति। निमित्तं तु आवश्यकमेव। निमित्तम् अस्ति चेत् कदाचित् व्यवधानम् अस्ति चेदपि, एतैः वर्णैः व्यवधानम् अस्ति चेदपि नत्वं भवति एव। किन्तु निमित्तस्य एव अभावे, निमित्ताभावे तु नत्वं कथमपि न भवति। सूर्यस्यैव अभावे सूर्यकिरणानां प्रसक्तिः कथं? सूर्यः एव नास्ति, सूर्यकिरणाः कथं वा आगच्छन्ति? निमित्तमेव नास्ति, तर्हि नत्वं कथं वा आगच्छति? अतः सीतायणम् इत्यत्रापि एषा एव गतिः। निमित्तमेव नास्ति, नत्वं कथं वा आगच्छति? नत्वनिमित्तभूतः रेफः षकारः वा नास्ति तत्र सीतायनम् इत्यत्र। तस्मात् सीतायनम् इत्येव रूपम्। नत्वप्रकरणम् अस्माभिः अपरिशीलितवद्भिः प्रयुज्येरन् सीतायणम् इत्यादीनि पदानि। अतः अस्माभिः किं करणीयमिति चेत् नत्वप्रकरणं किञ्चित् सावधानं परिशीलनीयम्। सीतायणम् इति यदुक्तम् इदानीं तत्सदृशानि अन्यानि कानिचित् उदाहरणानि श्रुतानि। कथम् इति चेत् अनुधाव्यमाणः, अनुधाव्यमाणः न भवति अनुधाव्यमानः।
चिन्त्यमाणे, चिन्त्यमाणे इति न भवति, चिन्त्यमाने। किमर्थं? नत्वस्य निमित्तं निमित्तमेव नास्ति अत्र। शशाङ्केण, चन्द्रः इत्यर्थे शशाङ्कः इति शब्दः अस्ति। शशाङ्केण, दोषः शशाङ्केन। माण्डलिकाणाम्, अत्रापि नकारस्य निमित्तमेव नास्ति, अतः माण्डलिकानाम्। उट्टङ्कणं, प्रसिद्धः एकः प्रयोगः अस्माभिः क्रियमाणः। उट्टङ्कणं करोति, नात्र उत्तुपसर्ग अस्ति, टङ्कनम् इति शब्दः अस्ति। नकारस्य नकारः कथम् आगच्छति? निमित्तमेव नास्ति खलु, रेफः नास्ति, शकारोपि नास्ति, तस्मात् कारणात् उट्टङ्कनम् इत्येव भवेत्, नत्वम् अत्र न भवति। एतत् सम्बद्धः अन्योपि शब्दः अस्ति, तत्सम्बद्धानि उदाहरणानि अपि बहूनि सन्ति, किञ्चित् अधिकं समयम् अपेक्षते, तस्मात् कारणात् अत्रैव समापनं करिष्यामि। अग्रिमकक्षायां मिलामः। नमो नमः।